रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा। तटाकादि च सन्तानम् एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रं च आयुतं शिवपूजनम्। कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम्। उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वं शिवार्पणम्। सालग्रामेषु विप्राणां तटाकं दशकूपयोः यज्ञकोटिसहस्रस्य एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एकबिल्वं।